विचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयतां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। सकारान्तः पयस् शब्दः नपुंसकलिङ्गः। पयस् प्लस सु। पयस् नाम जलम जलम क्षीरम इत्यर्थः। समोह नपुंसकात् इति लुक्। पयस् वृत्तो विसर्गो पयः पयः पयस् प्लस औ औनः नपुंसकाच्च इति औनः शी। पयस् प्लस शी पयसी पयसी पयस् प्लस जस् जश्शसोः शिः इति शी आदेशः। पयस् प्लस शी शी सर्वनामस्थानम् इति सर्वनामस्थानसंज्ञा। तदा नपुंसकस्य झलचः इति नुम् आगमः। पय नकारः सकारः शान्तमहतः संयोगस्य इति नान्तस्य उपधायाः दीर्घः। पयांस् नपुंसकस्य झलच नश्चापदान्तस्य झलि इति नकारान्तस्य स्थाने अनुस्वारादेशः। पयांसि इति रूपम्। पयांसि पयांसि पयः पयसी पयांसि। द्वितीया विभक्तिरपि एवमेव स्यात्। पयः पयसी पयांसि। तृतीया विभक्तेरारभ्य पुल्लिङ्गवदेव पुल्लिङ्गे यानि याः सकारान्ताः शब्दाः अस्माभिर्दृष्टाः तथैव रूपाणि स्युः। पयसा पयोभ्यां पयोभिः पयसे पयोभ्यां पयोभ्यः पयसः पयोभ्यां पयोभ्यः पयसः पयसां पयसी
पयस्सु तत्र रूपद्वयं स्यात् एकं रूपं विसर्गेण सह स्यात् विसर्गेण सह एकं रूपं स्यात् पयः सु इति वाशरी इति विसर्गस्य विसर्गादेशः तेन पयः सु इत्येकं रूपं विसर्जनीयस्य सः इति सकारेण सह सकारादेशयुक्तम् एकं अपरं रूपं स्यात् पयस्सु इति एवमेव अम्भस् शब्दः सकारान्तः अम्भस् जलम् इत्यर्थः अयस् नाम अयन् इत्यर्थः अयन् अयस् चेतः चित्तम् इत्यर्थः चेतस् छन्दस् तपस् तमस् तेजस् नभस् मनस् यशस् रजस् वक्षस् नाम चस्ट इत्यर्थः वक्षः वर्चस् वयस् शिरस् स्रोतस् एतेपि शब्दाः एवमेव स्युः सुपुंस शब्दः सुपुंस शोभनाः पुमांसः यस्य तत् इति विग्रहः शोभनाः पुमांसः यस्य तत् इति बहुव्रीहि समासः यस्मिन् तत् यस्य तत् यस्य कुलस्य वा नगरस्य वा स्यात् तत् तत् शोभनार्थे सु इत्यव्ययं प्रयुज्यते पुमांसः इत्यस्य प्रातिपदिकं किं पुमांसः इत्यस्य प्रातिपदिकं किं पुंस पुंस जस् अत्र अस्य समासत्वात् प्रातिपदिकसंज्ञायां सत्यां सुपो धातु प्रातिपदिकयोः इति सुपः लुक् समासस्य अंतर्वर्तिनः सुब्विभक्तेः सुपः लुक् स्यात्।
अस्य विशेष्यस्य क्लीबत्वात् विशेष्यस्य क्लीबत्वात् अस्यापि क्लीबत्वं स्यात्। विशेष्यं यदा क्लीबं भवति नपुंसकं भवति तदा विशेषणम् अपि क्लीबं स्यात्। अत्र विशेष्यं कुलं नगरम् इति यदि नपुंसकं भवेत् विशेषणं नपुंसकं भवेत् चेत् विशेष्यं नपुंसकं भवेत् चेत् विशेषणमपि नपुंसकमेव भवेत्। नपुंसकस्य स्वमोर्नपुंसकादिति सु इत्यस्य लोपो भवति। सुपुंस अत्र अनुस्वारः सकारः उभौ मिलित्वा संयोगः स्यात्। संयोगसंज्ञा वर्तते उभयोः। संयोगान्तस्य लोपः इति सकारस्य लोपो भवेत्। सकारस्य लोपो भवेत्। सु पुम् इति भवेत्। एवं सति निमित्तापाये नैमित्तिकस्याप्यपायः इति अनुस्वारस्य पुनरपि मकारादेशः स्यात्। अत्र अयम् अनुस्वारः पूर्वं मकारः आसीत् तदा नष्टापदान्तस्य झलि इति पूर्वं मकारस्य स्थाने अनुस्वारादेशः अभवत्। अधुना यदा झल् अनुस्वारादेशस्य निमित्तभूतः झल् वर्णः यदा गतः लुप्तः तदा निमित्तापाये नैमित्तिकस्याप्यपायः इति अनुस्वारस्य पुनरपि मकारादेशो भवेत्। तस्मात् सुपुम् इति मकार सुपुम्। विवचनं सरलं सुपुंसी इति। औनः स्थाने शी आदेशः नपुंसकाच्च इति। तस्मात् सुपुंसी इति रूपं भवेत्। बहुवचने सुपुं शी आदेशः जसः स्थाने शी आदेशः शी सर्वनामस्थानम् इति सर्वनामस्थानसंज्ञा तदा सुपुंस तत्र न अन्यत् सूत्रं किञ्चित् वर्तते। तत्र पुंसोऽसुं इति सूत्रं वर्तते। पूर्वमस्माभिः पुल्लिङ्गे दृष्टम् इदं सूत्रं पठतु। पुंसोऽसुं सूत्रं पठतु। पुंसः असुं स्यात्। पुंसः
सः असुङ् आदेशः स्यात् कदा स्यात् सर्वनामस्थाने विवक्षिते एव न तु सर्वनामस्थाने परे सर्वनामस्थान विवक्षायामेव नाम सर्वनामस्थानात् पूर्वमेव सर्वनामस्थान प्रत्ययस्य विधानात् पूर्वमेव तद्विवक्षायामेव तत्र असुङ् आदेशः भवेत्। सुपुंस जस् सुपुंस जस् अत्र मया जसः स्थाने शी आदेशः करणीयः किन्तु शी आदेशात् पूर्वमेव मया सर्वनामस्थान विवक्षा वर्तते। अधुनापि शी आदेशः न कृतः किन्तु मम मनसि तथा वर्तते अत्र शी आदेशः भवितव्यम् इति। इयमेव सर्वनामस्थान विवक्षा इति कथ्यते। यदा सर्वनामस्थान विवक्षा अस्ति तदैव तत्र जसः स्थाने शीन जसः स्थाने शीन सकारस्य स्थाने असुङ् आदेशः करणीयः पुंसोऽसुङ्। सुपुं अस् असुङ् इति अस् एव जस् तत्र निमित्तापाये नैमित्तिकस्याप्यपायः इति अनुस्वारस्य मकारः सुपुमस् जस् इति स्यात्। इदानीं जसः शी आदेशः जश्शसोः शीः इति शी आदेशः सुपुमस् शी ई अस्य सर्वनामस्थानसंज्ञा अस्य सर्वनामस्थानसंज्ञा सर्वनामस्थाने किं स्यात् झलन्तं नपुंसकमस्ति नपुंसकस्य झलचः इति ममागमः। शान्तसंयोगः शान्तमहतस्संयोगस्य इति नकारस्य उपधायाः दीर्घः संयोगस्य इति सुपुमांस् अत्र नकारस्य नश्चापदान्तस्य झलि इति नकारस्य स्थाने अनुस्वारः सुपुमांसि इति स्यात्। सुपुं सुपुंसि सुपुमांसि सुपुं सुपुंसि सुपुमांसि।
सुपुंसे सुपुंभ्यां सुपुंभ्यः सुपुंसः सुपुंभ्यां सुपुंभ्यः सुपुंसः सुपुंसोः सुपुंसां सुपुंसि सुपुंसोः सुपुंसु पुल्लिंगे यथा रूपाणि अभूवन् तथैव अत्रापि स्युः। इतः परम् अधः अधस्य शब्दः अधस् शब्दः पुल्लिंगे स्त्रीलिंगे च अस्माभिर्दृष्टम्। अधुना नपुंसके अधस् शब्दस्य रूपाणि अधस् सु समोर् नपुंसकादिति सु इत्यस्य लोपो भवेत्। अधस् ऋत्वविसर्गो अधः 1 1 2 1 प्रथमा एकवचनं द्वितीया एकवचनं च अधः इत्येव भवेत्। अधस् औ औङः शी आदेशः। तस्मात् पूर्वमेव किं स्यात् अत्र त्यदानीनामः इति सकारस्य स्थाने अकारः अद अ इति भवेत्। पररूपम् अतो गुणे इति पररूपं भवेत्। अद अद औ इति स्यात्। औङः शी आदेशः। अद शी शी नाम ई। आद्गुणः इति गुणः। आद्गुणः इति गुणः। अदे इति स्यात्। तदा अदशोषेर्दादुदोमः। अदशोषेर्दादुदोमः इति नकारस्य स्थाने मकारादेशः। एकारस्य स्थाने न उकारः ऊकारः। ए इति दीर्घं तस्मात् तस्य स्थाने ऊ इति दीर्घमेव आदिश्यते। अमू अमू इति स्यात्। अधः अमू। अधस् जस् जसः स्थाने अधस् अधस् इत्यत्र त्यदानीनामः पररूपम् अद इति भवेत्। अद जस् जसः स्थाने जश्यसोः शिः इति शी आदेशः। अद शी शी सर्वनामस्थानम्
नपुंसकस्य झलचः इति अजन्तस्य अङ्गस्य नुम् आगमः तदन् इ नकारान्तः नकारान्तस्य उपधायाः दीर्घः भवति सर्वनामस्थाने च सम्बुद्धौ इति इति नान्तस्य उपधाया दीर्घः अदान् अदानि इति भवेत् अदानि इदानीम् अदसोऽसेर्दादुलोमः इति अदानि इति इत्ययम् अमूनि इति भवेत् नकारस्य स्थाने मकारः आकारस्य स्थाने ऊकारः अमूनि असौ अमू अमूनि असौ अमू अमूनि तृतीया विभक्तेः आरभ्य पुंवत् शेषं पुंवत् इतः परम् अव्ययप्रकरणम् एवं सुबन्तप्रकरणम् अत्र समाप्तम् इति षड्लिङ्गप्रकरणम् अत्र समाप्तम् इतः परम् अव्ययप्रकरणम् अव्ययानि अव्ययं नाम किम् अव्ययम् इति काचन संज्ञा अव्ययसंज्ञाविधायकानि सूत्राणि अष्टाध्याय्यां वर्तन्ते वा न वा अष्टाध्याय्याम् अव्ययसंज्ञाविधायकानि सूत्राणि सन्ति वा न वा Is there? Where? Not there. Kim? First. अष्टाध्याय्याम् अव्ययप्रकरणं कुत्र अस्ति अव्ययसंज्ञाविधायकानि सूत्राणि स्वरादिनिपातम् अव्ययम् इत्यारभ्य एकचत्वारिंशत्तमं सूत्रं यावत् एकचत्वारिंशत्तमं सूत्रं यावत् सप्तत्रिंशत्तमात् सूत्रादारभ्य एकचत्वारिंशत्तमं सूत्रं यावत् अव्ययसंज्ञाविधायकानि सूत्राणि पठितानि वर्तन्ते स्वरादिनिपातमव्ययम्
स्थितश्चा सर्वविभक्तिः कृन्मेजन्तः त्वातोऽसुन् कसुनः अव्ययीभावश्च इति पञ्चसूत्राणि सन्ति। एतानि अव्ययसंज्ञाविधायकानि सूत्राणि। पञ्च एव सूत्राणि सन्ति अव्ययसंज्ञाविधायकानि। अत्र प्रथमं सूत्रमस्ति स्वरादिनिपातमव्ययम्। स्वरादिनिपातमव्ययम् पठतु। स्वरादिनिपातमव्ययम् स्वरादिनिपातमव्ययम् स्वरादयो निपाताश्च स्वरादयो निपाताश्च अव्ययसंज्ञाः स्युः। अव्ययसंज्ञाः स्युः। स्वरादयः निपाताः च अव्ययसंज्ञाः स्युः। अत्र द्वयोः अव्ययसंज्ञा विधीयते। एकं स्वरादि। स्वरादिः इति कश्चन गणः, स्वरादिगणः। स्वरादयः इति स्वरादिगणः कथ्यते। तत्र गणपाठः इति कश्चिदस्ति। अष्टाध्यायी संबद्धः कश्चन ग्रन्थविशेषः वर्तते गणपाठः इति। गणपाठे केचन गणाः पठिताः वर्तन्ते। तत्र यथा अस्माभिः पूर्वं कश्चित् गणः दृष्टः। कः गणः दृष्टः अस्माभिः पूर्वं? न, वादिः इति तु धातुपाठे वर्तते। गणपाठः कोऽपि गणः दृष्टो वा अस्माभिः? सर्वनामस्थानं तु संज्ञा। अत्र गणपाठः अस्ति। कः गणः? सर्वादिगणः इति कश्चन गणः वर्तते। सर्वादिगणः अयमपि गणपाठे पठितो वर्तते। सर्वादिगणः सर्वविश्व उभयडतरडतम अन्यतर इतर इत्यादयः सर्वादिगणे पठितानि वर्तते। सर्वादिगणः इत्येकः गणः। तथैव प्रादिगणः इत्यप्यस्माभिर्दृष्टः। प्रादिगणः, सर्वादिगणः। एवमेव अन्यः कश्चन गणः अस्ति स्वर आदिगणः इति। अयमेवात्र निर्दिश्यते स्वरादयः इति। स्वरादि इति स्वर आदिः येषां ते स्वरादयः। येषां शब्दानां स्वर शब्दः आदिः। तस्मिन् गणे आदौ स्वर शब्दः पठितः। तस्मादयं गणः स्वरादिः इति कथ्यते। स्वरादयः, स्वरादिगणः अथवा स्वरादयः इति कथ्यते। अस्मिन् पुस्तके स्वरादिगणः पठितः। स्वर अंतर प्रातर इति बहवो शब्दाः वर्तन्ते तस्मिन् गणे। एकस्मिन्नेव गणे बहवः शब्दाः गणे स्वरूपतो निर्दिष्टाः वर्तन्ते। किन्तु केचन शब्दाः अत्र गणे स्वरूपतो न निर्दिष्टाः, किन्तु
आकृत्या अवगम्यन्ते। यदि भाषायां संस्कृत साहित्ये संस्कृत वाङ्मये यदि कश्चन शब्दः दृश्यते, सः शब्दः अव्ययसंज्ञां लभते, अव्ययत्वेन प्रयुज्यते, किन्तु तस्य अव्ययसंज्ञा अन्यथा प्राप्ता नास्ति, तर्हि तादृशोऽपि शब्दः अस्मिन्नेव गणे परिगणनीयः। अवगम्यते खलु? आङ्ग्लभाषया न वक्तव्यं खलु? यदि कश्चन गणः दृश्यते किन्तु तस्य प्रयोगावसरे तस्य अव्ययत्वमपि अवगम्यते, अव्ययत्वेनैव प्रयुज्यते, किन्तु तस्य अव्ययत्वं कथम् आयाति, केन सूत्रेण तस्य अव्ययत्वं भवति इत्येतत् अस्माभिः अन्यथा वक्तुं न शक्यते। अन्येभ्यः सूत्रेभ्यः तस्य अव्ययसंज्ञा न भवति। तर्हि सः अपि गणः अस्मिन्नेव गणे अन्तर्भावितव्यः इत्यस्माभिरवगम्यते। एतादृशः गणः आकृतिगणः इति कथ्यते। तस्मात् स्वरादिगणोऽपि आकृतिगणः। आकृतिगणो नाम आकृत्या गण्यते यत्र इति आकृतिगणः। यः कोऽपि शब्दः, कश्चन शब्दविशेषः अस्मिन् गणे अन्तर्भवति वा न वा इति तस्य शब्दस्य आकृतिं परीक्ष्य अस्माभिर्निर्णेतव्यं भवति। आकृतिर्नाम तस्य शब्दस्य कथं प्रयोगः भवति, कस्मिन् रूपे प्रयोगः भवति इति तस्य आकृतिं परीक्ष्य, तस्य स्वरूपं परीक्ष्य, प्रयोगावसरे तस्य स्वरूपं परीक्ष्य निर्णेयं भवति। तादृशः गणः आकृतिगणः इति कथ्यते। आकृतिगणेऽपि केचन शब्दाः स्वरूपतः पठिताः वर्तन्ते गणपाठे, किन्तु एतावन्तः एव शब्दाः इति नियमः नास्ति। ये शब्दाः गणपाठे पठिताः ते एव शब्दाः अस्मिन् गणे भवेयुः इति नियमः नास्ति। अन्येपि शब्दाः ये तत्र प्रत्यक्षतो न पठिताः किन्तु अन्यत्र तथा प्रयुक्ता वर्तन्ते, तेषामप्यस्मिन् गणे परिगणनं भवितुमर्हति। तादृशो गणः आकृतिगणः इति कथ्यते। अवगम्यते खलु? यत्र स्वरादिगणः आकृतिगणः इत्युक्तम्। अन्ते आकृति न आहृति, आकृतिः। आकृतिः नाम तस्य रूपम् इत्यर्थः, कथं प्रयुज्यते इति दृष्ट्वा। स्वरादयः अव्ययसंज्ञाः स्युः इति एकः भागः। अस्यैव सूत्रस्य अपरः भागः निपातम् अव्ययम् इति। स्वरादयः अव्ययम्, स्वरादयः अव्ययसंज्ञाः स्युः। निपातम् अपि अव्ययं स्यात्। निपातं नाम किम्? निपातम् निपातः इति पुल्लिङ्गः प्रयुज्यते। निपातः इति पुल्लिङ्गशब्दः एव,
समाहारद्वन्द्वः स्वरादयश्च निपाताः च तेषां समाहारः इति स्वरादिनिपातम् इति एकवचनमस्ति एकवचनं नपुंसकं च समाहारद्वन्द्वः प्रायः नपुंसकलिङ्गः स्यात् तस्मादत्र निपातम् इति नपुंसकलिङ्गः दृश्यते किन्तु निपातशब्दः प्रायः पुल्लिङ्गे प्रयुज्यते तस्मात् निपातः निपाताः की निपातः नाम कः अयमपि दृष्टपूर्वः एव पूर्वमस्माभिर्दृष्टः निपातसंज्ञा अस्माभिः प्रागेव दृष्टा वर्तते कुत्र क्व दृष्टम् आदौ सन्धिप्रकरणे एव वर्तते संधिप्रकरणे एव अच्सन्धिप्रकरणे एव निपातसंज्ञा अस्माभिः दृष्टा तस्मिन् पुस्तके 24तमे पृष्ठे वर्तते चादयो सत्त्वे प्रादयः इत्येतत् सर्वं बहु पूर्वम् अस्माभिः दृष्टं तत्र निपातसंज्ञाविधायकानि सूत्राणि कुत्र सन्ति इति चेत् प्रथमाध्यायस्य चतुर्थे पादे प्रथमाध्यायस्य चतुर्थे पादे चतुर्थपादस्य 57तमं सूत्रम् सप्तपञ्चाशत्तमं सूत्रं षट्पञ्चाशत्तमं सूत्रं षट्पञ्चाशत्तमं सूत्रं तत्र प्राग्रीश्वरान्निपाताः प्रायः अनेकधा मया उक्तमिदम् इति मन्ये न एकवारं बहुशः उक्तं मया प्राग्रीश्वरान्निपाताः इति निपातसंज्ञाविधायकं सूत्रं न एतत्तु न सूत्रं न संज्ञाविधायकं सूत्रम् एतत्तु अधिकारसूत्रं निपाताः इति रीश्वरात् प्राक् अधिक्रियते तत्र 97तमं सूत्रं 97तमं यावत् अधिरीश्वरे तत्र अधिरीश्वरे इत्यत्र रीश्वरे इत्येतावत् पर्यन्तं निपाताः इति अधिक्रियते निपाताः इत्यस्य अधिकारः तत्र तावत्पर्यन्तं चलति तस्मात् ईश्वरे ईश्वरात् प्राक् निपाताः इति तत्र एतैः सूत्रैः चादयो सत्त्वे इत्येतैः सूत्रैः निपातसंज्ञा विधीयते चादयः असत्त्वे अयमपि दृष्टः
1114 किमस्ति निपात एकजना तत्तु तदपि अस्माभिः दृष्टमिति मन्ये प्रगृह्यसंज्ञा तत्र तत् प्रगृह्यसंज्ञासूत्रम् एकाच् निपातः प्रगृह्यसंज्ञः स्यात् प्रगृह्यम् इति संज्ञा वर्तते तत्र केषाञ्चित् वर्णानां केषाञ्चित् शब्दानां प्रगृह्यसंज्ञा अस्ति यत्र प्रगृह्यसंज्ञा अस्ति तत्र प्रकृतिभावः स्यात् अयमपि अस्माभिः सन्धिप्रकरणे दृष्टम् सन्धिप्रकरणे पश्यतु निपात एकाजनां तत्र निपात एकजना सन्धिप्रकरणे पूर्वं प्लुतप्रगृह्या अचिनित्यम् इति सूत्रमस्ति प्लुतप्रगृह्या अचिनित्यम् प्लुतप्रगृह्याः प्लुताः च प्रगृह्याः च प्लुताः नाम प्लुतं नाम किं ह्रस्वः दीर्घः प्लुतः प्लुतो वर्णः प्लुतः नाम त्रिमात्रो वर्णः मात्रात्रययुक्तः वर्णः प्लुतः इति कथ्यते ह्रस्व दीर्घ प्लुत ऊकालोच्छस्व दीर्घ प्लुतः इत्यस्माभिः प्लुतसंज्ञाविधायकं सूत्रं ह्रस्व दीर्घ प्लुतसंज्ञाविधायकं सूत्रं दृष्टम् तत्र प्लुतं प्लुतः इत्यस्ति प्लुतः अचिनित्यं प्रगृह्यं स्यात् प्रगृह्यं न प्रकृत्या स्युः प्लुताः अचिपरे प्रकृत्या भवन्ति नाम प्रकृतिभावः भवेत् प्रकृतिभावः नाम किम् प्रकृतिभावः नाम सन्धिर्न भवति इत्यर्थः सन्ध्यभावः यदि कश्चन प्लुतो वर्तते प्लुतादग्रे कश्चन अच् वर्तते तत्र सन्धिः प्राप्तः प्लुतस्य पूर्वस्य प्लुतस्य परस्य अचश्च तयोर्मध्ये सन्धिः प्राप्तः किन्तु सः प्राप्तः सन्धिः अनेन निषिध्यते यदि कश्चन प्लुतो वर्तते प्लुतादग्रे अच् वर्तते तर्हि प्रकृत्या भवेत् सः प्लुतः प्रकृत्या भवेत् नाम सन्धिः न भवेत् इत्यर्थः प्लुतः तथैव तिष्ठेत् सन्धिर्न भवेत् अचिपरे इत्थं प्लुतस्य प्रकृतिभावः विहितो वर्तते प्रगृह्याः अपि अचिनित्यं प्रकृत्या स्युः प्रगृह्याः अपि अचिनित्यं प्रकृत्या स्युः नाम किम् प्रगृह्यम् इति कश्चन संज्ञा प्रगृह्यसंज्ञा यस्य प्रगृह्यसंज्ञा वर्तते तत् अचिपरे प्रकृत्या स्यात् इति प्रकृत्या स्यात् नाम तस्यापि सन्धिर्न भवेत् एवमुक्त्वा इतः परम् एभिः सूत्रैः ईदूदे द्विवचनं प्रगृह्यम् इत्येतैः सूत्रैः प्रगृह्यसंज्ञा विधीयते किं प्रगृह्यं भवेदिति प्रगृह्यसंज्ञाविधायकानि सूत्राणि इमानि ईदूदे द्विवचनं प्रगृह्यम् इति
प्रगृह्य संज्ञा द्विवचनम ईत ऊत एत ईदूदेदंतम द्विवचनम प्रगृह्य संज्ञम भवेत्। तस्य दृष्टान्ताः हरि एतौ हरि इति द्विवचनं तत्र ईदन्तं द्विवचनं वर्तते तस्य अनेन प्रगृह्य संज्ञा अभूत्। ईदूदे द्विवचनं प्रगृह्यम् इति हरि इत्यत्र ई इति द्विवचनस्य प्रगृह्य संज्ञा अभूत्। प्रगृह्य संज्ञायां सत्यां किं भवति? प्लुत प्रगृह्य अचि नित्यम् इति प्रकृतिभावो नाम संधिर्न भवति। अन्यथा हरि एतौ इत्यत्र कः संधिः प्राप्तः? तत्र हरि एतौ इत्यत्र एचो यवायावः न एचो यवायावः इको यणचि हर्यौ हर्येतौ इति यण् आदेशः प्राप्तः इको यणचि प्रकृत्या इत्युक्ते प्रकृत्या इत्युक्तेः तत्र संधिः न भवति। हरि इति तथैव तिष्ठति। प्रकृत्या नाम स्वरूपेण तिष्ठति इत्यर्थः। स्वरूपं विहाय अन्यं वर्णं न स्वीकरोति इत्यर्थः। तदेव प्रकृत्या इत्यस्य अभिप्रायः। ईदूदेदन्तं द्विवचनं प्रगृह्यम्। तथैव निपात एकाजनाम् इत्यपि प्रगृह्य संज्ञा विधायकमेव सूत्रम्। एकः अच् एकः एव अच् तादृशः निपातः निपाते कदाचित् एकः अच् एव निपातः स्यात्। एकः अच् नाम एकः एव वर्णः स्यात् सोऽपि अच् स्यात् स्वरः स्यात्। तादृशाः निपाताः सन्ति। यथा अ उ ए इत्यादयः निपाताः सन्ति। तेषामपि प्रगृह्य संज्ञा भवेत्। एकाच् निपातः प्रगृह्यः। अत्र इदं सूत्रं निपातसंज्ञां न विदधाति। किं कां संज्ञां विदधाति इदं सूत्रं? निपात एकाजनान् इति सूत्रं कां संज्ञां विदधाति? प्रगृह्य संज्ञां विदधाति। अस्य अत्र दृष्टान्ते पश्यतु। ई इन्द्रः इत्यस्ति। ई इति कश्चन शब्दः वर्तते। ई इत्यस्य पूर्वं निपातसंज्ञा स्यात्। प्रथमतः तस्य निपातसंज्ञा स्यात्। केन सूत्रेण निपातसंज्ञा स्यात् इत्युक्ते केन सूत्रेण ई इत्यस्य निपातसंज्ञा स्यात् इत्युक्ते केन सूत्रेण निपातसंज्ञा स्यात् ई इत्यस्य येषु सूत्रेषु केन सूत्रेण निपातसंज्ञा विधायकेन सूत्रेण स्यात् खलु। अत्र प्राग् ईश्वरात् निपाताः तत्तु अव्ययसंज्ञा विधायकं सूत्रं भोः। निपातसंज्ञा विधायकानि सूत्राणि कुत्र वर्तन्ते? प्रथमाध्यायस्य चतुर्थपादस्य षट्पञ्चाशत्तमात् सूत्रादारभ्य प्राग्ईश्वरान् निपाताः इत्येतस्मात् परं यानि सूत्राणि वर्तन्ते चादयो सत्त्वे प्रादयः इत्येतेषु सूत्रेषु
कश्चन किंचित सूत्रं स्यात् येन तस्य निपातसंज्ञा भवेत् आदौ ततः परं निपातसंज्ञायां प्राप्तां सत्यां निपातसंज्ञायां प्राप्ते सति प्रगृह्य संज्ञा भवेत् निपात एकाजनाम् इति प्रगृह्य संज्ञायां सति प्रगृह्य संज्ञायां सत्यां प्लुत प्रगृह्य अचिकित्यम् इति प्रकृतिभावः स्यात्। एवं निपातम् अव्ययम् निपातं नाम निपातम् इति काचन संज्ञा निपातः इति काचन संज्ञा वर्तते निपातसंज्ञा अन्यत्र विहिता वर्तते यस्य निपातसंज्ञा भवति तस्य अनेन अव्ययसंज्ञा अपि विधीयते नाम एकस्य यस्य एका संज्ञा अस्ति तस्यैव अपरा संज्ञा अव्ययम् इति अपरा संज्ञा अनेन विधीयते तत्र अव्ययम् इति नपुंसके प्रयुज्यते प्रायः निपातः इति पुल्लिङ्गे प्रयुज्यते। एवं स्वरादयो निपाताश्च अव्ययसंज्ञाः स्युः स्वरादयः निपाताः ते अव्ययसंज्ञाः स्युः सर्वे निपाताः अव्ययाः स्युः सर्वे निपाताः अव्ययानि स्युः सर्वाणि अव्ययानि निपाताः भवन्ति वा सर्वाणि अव्ययानि निपाताः भवेयुः वा न वा no all avyayas are not nipatas all nipatas are avyayas एवं स्वरादिगणः अत्र प्रदर्श्यते स्वर अंतर इत्यादयः शब्दविशेषाः स्वरादिगणे वर्तन्ते अग्रे श्वः पश्यामः।